महिमा अतो जायास्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्बहुदैः पुरुषः पादोऽस्तेहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानुष्ठने अपि तस्मात् विराट जायत विराजो आदिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासिताजम् ग्रीष्मायुष्मान् शरद्गमिः सप्तास्यासनपरिधयः त्रिसप्तसमिधा कृताः देवा यज्ञं तन्वानः अवद्नन् पुरुषं पशुं तर्यज्ञं महिष्य प्रोक्षन्नः पुरुषं जातमकृतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः समृतं पृष्ठाद्यं पशुभिस्ताभिश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः ऋजः सामानि जग्मिरे छन्दागं श्रियग्मिरे तस्मात् यजुस्तस्मात् अजायत तस्मादश्वा अजायन्त एके चोभयाततः गावो जग्मिरे तस्मात् जाता अजावयः यत्पुरुषं व्यदतुः प्रतिदाय कल्पयन् मुखं किमस्य बाहुरुपादामुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरोदरस्य यद्वैश्यः पद्भ्यां शुद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणवायुरजायत नाभ्यामासीदन्तरिक्षं शीर्ष्णोऽग्निः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्राः तथा लोकान् अकल्पयन् वेदाभिनेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते दाता पुरस्तादमुदाजहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् विलय्य भवति नान्यपन्थायणाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते मनापं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः आद्यः सम्भूतपृथिवेरसाच्च विश्वकर्मणः समवर्तताहि तस्य द्रष्टा विदर्भोपमेति तत्पुरुषस्य विश्वमाजानमुग्रे वेदाभिनेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् मृतय्य भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिः मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः संवशे रीचते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिष्यान् अमुं मनिष्यान् सर्वं मनिष्यान् ॐ तच्छन्योरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जातुमेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे शिवः ॐ भूर्भुवः स्वाहा ॐ सहना भवतु सहनौ भुनक्तु समवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ द्यौः शान्तिः पृथिवी शान्तिरापः
शान्तयः शान्तिर्विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि अथ पाणिमन्त्रः ओम विदर्भदये नमः विदर्भकान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्यलिङ्गाय नमः सुवर्णलिङ्गाय नमः दिव्यलिङ्गाय नमः भवलिङ्गाय नमः सर्वलिङ्गाय नमः शिवलिङ्गाय नमः ज्वाललिङ्गाय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमेश्वर सर्वलिङ्गं स्थापयति पाणिमन्त्रं नमो नमः श्रीमज्जगद्गुरो पंच